श्री गुरुभ्यो नमः। सर्वेभ्यः नमस्काराः। अद्यतनीयकक्षां प्रति हार्दं स्वागतं। मङ्गलश्लोकपुरस्सरं कक्षाम् आरभामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तये आयासाया परं कर्म विद्यान्या शिल्पनैपुणम्। मातृश्री अनुवर्तयन्तु। नमस्काराः सर्वेभ्यः। ह्यस्तनपाठे प्रश्नाः सन्ति वा? प्रश्नाः न सन्ति इति भावयामि। अग्रे गच्छामः तर्हि। ह्यः किं चिन्तनं क्रियमाणमासीत् अस्माभिः इत्युक्ते आकृतिपक्षे अर्थात् सिद्धे शब्दार्थसम्बन्धे इत्यत्र यः सिद्धे अर्थे क्षम्यतां सिद्धे शब्दे अर्थे सम्बन्धे इति यः विग्रहः दर्शितः सः आकृतिपक्षे विग्रहः स्वीकर्तव्यः इति निरूपणं कृतं। तर्हि अस्माभिः तु द्रव्यपक्षोऽपि आश्रियते। तर्हि तत्पक्षे कथं विग्रहः इति चेत् अत्रापि विग्रहः दर्श्यते सिद्धे शब्दे अर्थसम्बन्धे च इति। अत्र इदानीं प्रश्नः एकः भवति, शब्दस्य तावत् द्रव्यपक्षं वा पक्षः वा भवतु आकृतिपक्षो वा भवतु उभयपक्षेऽपि नित्यत्वं वर्तते तस्य शब्दस्य, परन्तु अर्थ अनन्तरं सम्बन्धयोः नित्यत्वं कथं द्रव्यपक्षे इति प्रश्नः भवेत्। सम्यक् वा? आकृतिपक्षे तु सर्वेषामपि नित्यत्वमेव स्वतः वर्तते, परन्तु द्रव्यपक्षे द्रव्याणाम् अनित्यत्वात् शब्दस्य यद्यपि नित्यत्वं वर्तते, शब्दः सर्वथापि नित्यः, द्रव्यपक्षः वा भवतु आकृतिपक्षो वा भवतु, परन्तु अर्थसम्बन्धयोः तु अनित्यत्वं वर्तते खलु। तर्हि कथमिदानीं द्रव्यपक्षे अर्थसम्बन्धयोः नित्यत्वम् इति कदाचित् प्रश्नः भवेत्। सम्यक् वा? अतः तत्र उच्यते द्रव्यपक्षे अर्थसम्बन्धयोरपि नित्यत्वं वर्तते। तच्च नित्यत्वम् अर्थसम्बन्ध इत्यनयोः अर्थः इति यद्वर्तते तत् सम्बन्धस्य विशेषणम् इति विशेषणविशेषभावमादाय तत्र नित्यत्वं प्रतिपादयन्ति। कथं तद् नित्यत्वं प्रतिपाद्यते इति चेत् यद्यपि अर्थः अनित्यः, सम्यक् वा? यद्यपि द्रव्यपक्षे अर्थः अनित्यः तथापि तत्र इदानीं विद्यमानस्य सम्बन्धस्य नित्यत्वं कथम्? अनित्ये अर्थे विद्यमानः यः सम्बन्धः तस्य कथं नित्यत्वम् इति चेत् तत्र योग्यतालक्षणत्वात् सम्बन्धस्य इति उच्यते। सम्बन्धः यः वर्तते तत्र तादृशी योग्यता वर्तते। कीदृशी योग्यता? योग्यता नाम का इति चेत् अर्थप्रतिपादनशक्तिः। योग्यता इत्यनेन अर्थप्रतिपादनशक्तिः गृह्यते। तर्हि अर्थप्रतिपादनशक्तिः सम्बन्धस्य अस्ति इति कृत्वा सम्बन्धः नित्यः इति उच्यते। सम्यक् वा? शब्दे विद्यमानः यः अर्थः सः अर्थः सम्बन्धं विना प्रतिपादयितुं न शक्यते, न शक्नुमः। सम्यक् वा? यदि तर्हि अर्थप्रतिपादनशक्तिः कस्य वर्तते इत्युक्ते सम्बन्धस्य वर्तते। सम्बन्धः अस्ति चेदेव शब्दे विद्यमानः अर्थः प्रतिपादयितुं शक्यते। तर्हि एतादृशी योग्यता सम्बन्धस्य अस्ति इति कृत्वा सम्बन्धस्य नित्यत्वं, सम्बन्धस्य नित्यत्वात् अर्थः यः वर्तते तस्यापि नित्यत्वं, यतः सम्बन्धः तावत् अर्थस्य खलु भवति। तर्हि सम्बन्धस्य नित्यत्वात् शब्दस्यपि नित्यत्वं वर्तते, योग्यतालक्षणत्वात् सम्बन्धस्यापि नित्यत्वं प्रतिपादितं। तर्हि एतयोः नित्यत्वात् तयोर्मध्ये विद्यमानः यः अर्थः तस्यापि
नित्यत्वम् अर्थात् शब्द अनन्तरं सम्बन्धयोर्मध्ये विद्यमानः यः अर्थः तस्यापि नित्यत्वम् आयाति। ज्ञातं वा एतावत्? ज्ञातं खलु? एकवारं पङ्क्तिं पठामि। यदि समन्वयः न भवति चेत् प्रष्टुं शक्यते। सिद्धे शब्दे अर्थसम्बन्धे च इति द्रव्यपक्षे अयं विग्रहः इत्याशयः। नित्यः हि अर्थवताम् अर्थैः अभिसम्बन्धः। अर्थवतां शब्दानाम् अर्थैः सह यः सम्बन्धः सः नित्यः इत्यर्थः। किमर्थम् इति चेत् योग्यतालक्षणत्वात् सम्बन्धस्य योग्यतालक्षणत्वात्। योग्यतालक्षणं नाम किमिति चेत् योग्यता नाम अर्थप्रतिपादनशक्तिः। अर्थप्रतिपादनशक्तिः सम्बन्धस्य वर्तते इति कृत्वा तस्य नित्यत्वम् इत्यर्थः। तदेव प्रतिपकारः तत्र स्पष्टं लिखति अर्थसम्बन्धे च इति। द्रव्यपक्षे द्रव्यस्य अनित्यत्वात् अर्थग्रहणं सम्बन्धविशेषणार्थमुपात्तम्। सम्यक् वा? अर्थग्रहणं सम्बन्धस्य विशेषणं, सम्बन्धः विशेष्यं। तर्हि अर्थसम्बन्धयोर्मध्ये विशेषणविशेषभावः वर्तते इत्यर्थः। सम्यक् वा? अनित्ये अर्थे कथं सम्बन्धस्य नित्यता इति चेत् योग्यतालक्षणत्वात् सम्बन्धस्य योग्यतालक्षणत्वात् नित्यत्वम् इत्यर्थः। सम्यक् वा? अग्रे किं वदति? तस्याश्च शब्दाश्रयत्वात् इति उच्यते। तस्याः इत्युक्ते योग्यतायाः इत्यर्थः। अर्थप्रतिपादनशक्तिर्या वर्तते तस्याः इत्यर्थः। तस्याश्च शब्दाश्रयत्वात् अर्थात् योग्यता लक्षणः सम्बन्धः यः वर्तते सः सम्बन्धः इदानीं किमाश्रित्य भवति इत्युक्ते शब्दमाश्रित्य। एवं खलु? सम्बन्धः सर्वदा शब्दमाश्रित्य भवति। तर्हि तस्याश्च शब्दाश्रयत्वात् इति उच्यते। शब्दस्य च नित्यत्वात्। शब्दः तु नित्यः इति कृत्वा तदाश्रयीभूतः यः सम्बन्धः तस्यापि नित्यत्वम् इत्यर्थः। तर्हि शब्दसम्बन्धयोः नित्यत्वात् ताभ्यां प्रतिपाद्यमानः यः अर्थः सोऽपि अवश्यं नित्यः एव भवति। तर्हि अनित्येऽपि द्रव्यपक्षे शब्दार्थसम्बन्धानां तु नित्यत्वं वर्तते एव इति प्रतिपादितम् एतावता। एतावत् स्पष्टं खलु? पङ्क्तिसमन्वयः जातः खलु? महोदये, आदौ एव एकः संशयः जातः। अत्र अर्थः किमर्थं अनित्यत्वं प्राप्नोति? पश्यन्तु, शब्द इदानीं गौः इति वर्तते, अस्तु वा? गौः इति शब्दस्य कः अर्थः? शासनादिवत् पदार्थः खलु? आम्। तस्य नित्यत्वम् अस्ति वा? तद् न नश्यति वा? न नश्यति। न नश्यति वा? शासनादिवत् पदार्थः न नश्यति वा? एव द्रव्यं तु नश्यति एव। सम्यक् खलु? तर्हि तदर्थस्य अनित्यत्वम् अस्ति एव खलु? आम्, द्रव्ये तु अनित्यत्वम् अस्ति, परन्तु अर्थः मया द्रव्यं न उच्यमानम् अस्ति। गौः इति शब्दस्य अर्थः कः? गौः इति शब्दस्य अर्थः कः इत्युक्ते शासनादिमत् पदार्थः इत्यर्थः खलु? एवं खलु? तर्हि तद्यदस्ति शासनादिमद्यः पदार्थः, गौः इति शब्दस्य यः अर्थः, सः अर्थः नश्यति खलु? प्रध्वंसाभावः वर्तते। अस्तु खलु? तस्य नित्यत्वम् इति उच्यते तत्र। अस्तु, धन्यवादः। अवगतं खलु अन्येषां कृतेपि? एतावद् सर्वेषां कृते अपि स्पष्टं वर्तते इति चिन्तयामि। इदानीं तर्हि पश्यन्तु, एतावता किम् अस्माभिः चिन्तितं नाम प्रतिपक्षे कथं विग्रहः, द्रव्यपक्षे कथं विग्रहः इति एतावत् चिन्तनं कृतमस्ति। सम्यक् वा? इतः परं किम् उच्यते इति चेत् आकृतिपक्षे यः सिद्धे शब्दे अर्थे सम्बन्धे च इति यः विग्रहः दर्शितः खलु आकृतिपक्षे, आकृतेः नित्यत्वमादाय
सः विग्रहः तत्रैव स्वीकर्तव्यः इति एतावता पूर्वं निरूपणं कृतमस्ति। सम्यक् वा? इतः परं द्रव्यवादी आक्षेपं करोति यत् द्रव्यपक्षे एव सः विग्रहः वक्तव्यः, न तु आकृतिपक्षे इति। अत्र पश्यन्तु, आकृतिपक्षे अयं विग्रहः सिद्धे शब्दे अर्थे सम्बन्धे च इति विग्रहः तस्मिन् पक्षे स्वीकर्तव्यः इति आक्षिप्ते आकृतिपक्षे इति उक्तम्। किमर्थम् इत्युक्ते आकृतेः नित्यत्वात्। एवं खलु, आकृतेः नित्यत्वात् अयं विग्रहः आकृतिपक्षे स्वीकर्तव्यः इति खलु एतावत्पर्यन्तं प्रतिपादितम्। तैः उक्तमासीत् तत्र इदानीं द्रव्यवादी किं वदति इत्युक्ते आकृतिः न नित्या अपि तु द्रव्यं नित्यम्, अतः द्रव्यपक्षे एव अयं विग्रहः वक्तव्यः द्रव्यस्य नित्यत्वात् इति आक्षेपं करोति। इतः परं किं चिन्तनं क्रियते इति ज्ञातं खलु? आं महोदय, आं महोदय। यदा घटः घटस्य आकृतिः नश्यति, परन्तु मृत्यु नित्यमेव एवम्। एवं खलु? पश्यन्तु, अत्र इदानीम् आकृति इत्यनेन वयं वैयाकरणाः घटत्वादि रूपाय आकृतिः अस्ति तत्तु स्वीकुर्मः, तैः सह अन्यदपि अस्माभिः आकृतित्वेन स्वीक्रियते। इदं ज्ञायते खलु? चतुर्धा वयम् आकृतेः लक्षणं वदामः। आं महोदय। आकृतिग्रहणात् जातिः लिङ्गानां च न सर्वभाक् सकृदाख्यात निर्ग्राह्या गोत्रं च चरणैः सह इति जातेः लक्षणम् अस्माभिः उच्यते। अस्तु, अत्र यद् विवक्षितं तदधुना अहं वदामि। आकृतिग्रहणात् जातिः इति अस्माभिः उच्यते। आकृत्या यज्ञायते अवयवसंस्थानव्यङ्ग्याय सा आकृतिः इत्यपि अस्माभिः स्वीक्रियते, न केवलं घटत्वम् इति। इदं ज्ञातं खलु? आकृतिः इत्यनेन वयं किम् अवयवसंस्थानं स्वीकुर्मः, अस्तु वा? तद्पक्षे इदानीम् अत्र निरूपणं करोति, तस्य नित्यत्वं प्रतिपादयति। अयं द्रव्यपक्षी यः वर्तते, द्रव्यवादी यः अस्ति, सः द्रव्यस्य नित्यत्वम् आकृतिग्रहणात् जातिः इति यद् जातेः लक्षणमुक्तं खलु, तदादाय नित्यत्वं प्रतिपादयति, अस्तु वा? कथम् इति तत्र अग्रे उच्यते। इदानीं पश्यन्तु, इदानीम् एकः मृदा निर्मितः एकः पिण्डः वर्तते वा? सः पिण्डः यदा वयं तस्य पिण्डस्य या आकृतिः वर्तते, ताम् आकृतिं यदा नाशयामः तदा इदानीं मया तेन पिण्डेन घटः कर्तव्यः अस्ति। तर्हि घटकरणवेलायां मया पिण्डरूपा या आकृतिः आसीत् सा आकृतिः नाशिता। पिण्डरूप आकृतिम् उपमृद्य नाशयित्वा अहं किं करोमि? घट आकृतिं करोमि। सम्यक् वा? तत्र इदानीं पश्यन्तु, आकृतिः भिन्ना जाता अस्ति। पूर्वं पिण्डरूपेण आसीत्, अधुना तु घटरूपेण सा आकृतिः दृश्यमाना अस्ति। परन्तु अत्र विद्यमानं यद् मृद्रूपं द्रव्यं तत्तु एकमेव। पिण्ड आकारेण यदा आसीत् तदापि मृत् इति द्रव्यं यदस्ति तत्तु तदेव आसीत्। यदा तया एव मृदा मया घटः कृतः तदा पूर्वं पिण्डरूप आकृतिः या आसीत् सा नष्टा, घटरूप आकृतिः इदानीम् उत्पन्ना, परन्तु द्रव्यं तु तदेव। एवमेव इदानीम् अहं घटाकृतिं नाशयित्वा यदि कुण्डाकृतिं करोमि चेत् तत्र मृत्तु सा एव वर्तते, केवलम् आकृतिः भिन्ना जाता। सम्यक् वा? तर्हि अत्र सर्वत्रापि द्रव्यं यदस्ति मृद्रूपं तत्तु एकमेव, तत्तु न नष्टम् अस्ति एव, परन्तु आकृतिः भिन्ना भिन्ना जाता। आदौ पिण्डाकारेण आसीत्, नाशे सति घटाकारः उत्पन्नः, घटाकृतिः यदा उत्पन्ना तस्य नाशे सति कुण्डिका अस्माभिः तेन निर्मिता इति कृत्वा इदानीं कुण्डिकायाः या आकृतिः सा उत्पन्ना। तर्हि अत्र सर्वत्रापि आकृतिः तु अनित्या इति ज्ञायते। मृत्यु एका एव, द्रव्यं यदस्ति तदेकमेव। तर्हि आकृतिः अनित्या इति अनेन ज्ञायते इति द्रव्यवादी आकृतेः अनित्यत्वं प्रतिपादयति। इदं खलु कथम् अनित्यत्वमिति? आं महोदय। यदि वेगः भवति चेत् वदन्तु, क्लेशो नास्ति। कदाचित् पाठनवेलायां समीचीनं। समीचीनम्।
वेगः भवति चेत् वदन्तु वा। एतावत् स्पष्टं खलु। इतोपि एकम् उदाहरणान्तरमपि तत्र दर्श्यते। सुवर्णस्य उदाहरणं दर्शयन्ति। सुवर्णस्य पिण्डः यः भवति सः यदा तस्य किम् अग्निना संयोगे सति तस्य काचित् आकृतिः कर्तव्या चेत् आदौ तस्य द्रवरूपं क्रियते। तदनन्तरं रुचका, अनन्तरम् अत्र इदानीं तैः निरूपणं कृतमस्ति कटका, रुचका, स्वस्तिकाः इत्येवं बहुभिः प्रकारैः अस्माभिः तस्य निर्माणं क्रियते। एवं खलु सुवर्णस्य बहुभिः आकृतिभिः सुवर्णस्य निर्माणं क्रियते, परन्तु सर्वत्रापि सुवर्णं तु एकमेव, द्रव्यं तु एकमेव, आकृतिः केवलं भिद्यते। सम्यक् वा? तर्हि द्रव्यं न अनित्यम्, अपि तु द्रव्यं नित्यम्, अपि तु जातिरेव अनित्या इति इदानीम् अत्र प्रतिपाद्यते। अहम् एकवारं पङ्क्तिं पठामि, यदि समन्वयः न भवति चेत् वदन्तु, अस्तु वा? समन्वयं कुर्मः। अथवा द्रव्ये एव पदार्थे एषः विग्रहः न्याय्यः। कः विग्रहः? सिद्धे, शब्दे, अर्थे, सम्बन्धे इति यः विग्रहः वर्तते सः आकृतिपक्षे न, अपि तु द्रव्यपक्षे एव युक्तः। किमर्थम् इति चेत् द्रव्यं हि नित्यम्, आकृतिः अनित्या इति उच्यते। एतावदवगतं खलु? इदानीं कथम् आकृतेः अनित्यत्वम् इति चेत् तत्र उदाहरणं दर्शयति। एवं हि दृश्यते लोके मृत् कयाचिदाकृत्या युक्ता पिण्डो भवति, पिण्डाकृतिमुपमृद्य घटिकाः क्रियन्ते, घटिकाकृतिमुपमृद्य कुण्डिकाः क्रियन्ते। अत्र सर्वत्रापि मृद्रूपं यद्द्रव्यं तत्तु एकाकारतया प्रतीयते इति कृत्वा तद् न अनित्यम्, आकृतिः भिन्ना भिन्ना भवति इति कृत्वा आकृतेः अनित्यत्वम् इति ज्ञायते। कोऽपि एकम् उदाहरणान्तरं दर्शयन्ति। तथा सुवर्णं कयाचिदाकृत्या युक्तं पिण्डो भवति, पिण्डाकृतिमुपमृद्य रुचकाः क्रियन्ते, रुचकाकृतिमुपमृद्य कटकाः क्रियन्ते, कटकाकृतिमुपमृद्य स्वस्तिकाः क्रियन्ते। पुनरावृत्तः सुवर्णपिण्डः पुनरपरया आकृत्या युक्तः हदिराङ्गारसवर्णे कुण्डले भवतः आकृतिः अन्या च भवति, द्रव्यं पुनः तदेव। आकृत्युपमर्देन द्रव्यमेव अवशिष्यते इति कृत्वा द्रव्यस्यैव नित्यत्वं न तु आकृत्याः इति ज्ञायते। अत्र किं रुचकाः कटकाः इति प्रयोगः कृतः वर्तते। तेन शब्देन काचित् आकृतिः उच्यते। आकृति वाचकाः शब्दाः ते सर्वेपि गृह्यन्ते। एतावद् अवगतं खलु? महोदये, अत्र केषुचित् द्रव्येषु एव तादृशं नित्यत्वं भवति किल? नैव सर्वेषामपि नित्यत्वं वक्तुं शक्नुमः। उपरि तु अत्र आकृतिर्विषये अत्र उदक्रियते किल? आकृतिः एव नित्यं भवति, द्रव्यं तु अनित्यं भवति। अत्र निरूपितं द्रव्ये तु अनित्यत्वम् अस्ति। तद् कथं, तद् कां जातिमादाय निरूपितम् इत्युक्ते घटत्वम् इति या जातिः अस्ति खलु, तदादाय किमुक्तमासीत्? द्रव्यस्य अनित्यत्वं जातेः च नित्यत्वम् इति प्रतिपादितम्। अत्र इदानीम् आकृतिग्रहणा जातिः इति या जातिर्वर्तते खलु, तामादाय नित्यत्वं प्रतिपाद्यमानमस्ति। वस्तुतः पश्यन्तु, वस्तुतः घटत्वरूपा या जातिः अस्ति खलु सा जातिरपि अनित्या एव, सापि न नित्या। किमर्थम् इति चेत् ब्रह्मज्ञानं यदा भविष्यति तदा सर्वमपि नश्यति खलु। गोत्वादिजातिरपि अनित्य इत्येव खलु ज्ञायते तदा तु। अतः तस्याः अपि अनित्यत्वमेव वर्तते। गोत्वादिरूपा या जातिरस्ति खलु सापि अनित्या एव। किन्तु द्रव्यं तु नित्यमिति उच्यते। किमर्थम् इति चेत् द्रव्यं यदस्ति द्रव्यशब्देन ब्रह्म तत्त्वम् उच्यते अत्र। अवगम्यते। अतः द्रव्यस्य नित्यत्वम् इत्यर्थः। तदेव तत्र प्रतिपकारः लिखति।
पश्यन्तु असत्योपाध्यवच्छिन्नं ब्रह्मतत्त्वं द्रव्यशब्दवाच्यम् इत्यर्थः। अतः द्रव्यं नित्यम्। उपाध्यवच्छिन्नं यद् शुद्धं ब्रह्म वर्तते तदेव द्रव्यशब्देन अत्र इदानीम् उच्यते। अतः द्रव्यस्य नित्यत्वं जातेस्तु अनित्यत्वम् इत्यर्थः। आकृतिरिति संस्थानं, संस्थानम् इत्युक्ते अवयवयुक्तमित्यर्थः। ब्रह्मदर्शने च गोत्वादिजातेः अपि असत्यत्वात् अनित्यत्वम्। एवं खलु ब्रह्मज्ञानं यदा भविष्यति तदा गोत्वादिकं यदस्ति तदपि असत्यम् इति ज्ञानं भविष्यति, इदं सर्वं नास्ति इति। अतः तस्याः अपि अनित्यत्वम् इत्यर्थः। इदं कथम् अवगम्यते इति चेत् तत्र श्रुतिरपि प्रमाणं वर्तते। आत्मेवेदं सर्वम् इति श्रुतिः। सर्वम् आत्मा एव, आत्मा इत्यनेन प्रकृते ब्रह्म इत्यर्थः। तर्हि सर्वमपि आत्मा एव इति उक्तत्वात् गोत्वादिकं सर्वं नास्ति किमपि इति ज्ञायते। श्रुतिरेपि तत्र प्रमाणं वर्तते इति प्रमाणमपि अत्र दर्शितम्। एतावत् सर्वेषां कृतेपि अवगतं खलु? यदि एवं चेत् तर्हि सर्वे अपि ब्रह्मत्वं प्राप्नुवन्ति। तर्हि किमर्थं प्रमाणीकर्तुं पुनः पुनः प्रमाणीकर्तुं आवश्यकम्? यदि ब्रह्म प्राप्तव्यं, ब्रह्मज्ञानं भवेत्, तर्हि इदं सर्वं वक्तव्यं खलु। ब्रह्म इदं सर्वं न उच्यते चेत् ब्रह्मज्ञानं वा कथं भविष्यति? अस्तु महोदय, खलु, अतः उच्यते तावदेव। इदं सर्वमपि नेति नेति इति वाक्येन सर्वस्यापि अन्ततो गत्वा निरासः एव क्रियते। इदं सर्वं यदृश्यमानं तत्सर्वं न इत्येव। तेषां कृतेपि स्पष्टं खलु एतावत्? एतद्विषये प्रश्नाः न सन्ति खलु? प्रायः नास्ति इति भावयामि। इतः परम् एतावता तर्हि किम् उक्तम् इत्युक्ते द्रव्यपक्षे सः विग्रहः स्वीकर्तव्यः इति खलु। द्रव्यमेव नित्यम्, आकृतिस्तु अनित्या इति खलु। इदानीं पुनः किं वदन्ति इत्युक्ते आकृतिपक्षे अपि अयं विग्रहः वक्तुं शक्यते, युक्तः इति प्रतिपाद्यते। किमर्थम् इत्युक्ते आकृतेः अपि नित्यत्वं वर्तते। व्यावहारिकं नित्यत्वम् इति स्वीकर्तव्यमत्र, न पारमार्थिकं नित्यत्वं। नित्यत्वं तु वर्तते इति साधयन्ति। कथं तस्य नित्यत्वम् इति चेत् पश्यन्तु, इदानीं पुस्तक आकृतिः या वर्तते सा आकृतिः, इदानीं मम समीपे विद्यमानमेकं पुस्तकमस्ति, तद् नष्टम् इत्युक्ते अन्यस्मिन् अपरस्मिन् पुस्तके तु वर्तते खलु तत्। एकस्मिन् पुस्तके पुस्तकाकृतिः नष्टा इति कृत्वा न सर्वत्रापि नष्टा सा आकृतिः, अन्यस्मिन् पुस्तके तु वर्तते एव। सम्यक् खलु? तर्हि एतावता वयं किं वक्तुं न शक्नुमः, एकत्र नश्यति इति कृत्वा अन्यत्र कुत्रापि नास्ति इति तु वक्तुं न शक्यते। एकत्र घटः नष्टश्चेत् अन्यत्र घटे तु घटाकृतिः वर्तते एव। तावता इदानीं सा आकृतिः अनित्या इति अस्माभिः वक्तुं न शक्यते खलु। अतः आकृतिः न अनित्या, अपि तु आकृतिरपि नित्या इति इदानीम् अत्र प्रतिपाद्यते। तु आकृतावपि पदार्थे एषः विग्रहः न्याय्यः, सिद्धे शब्दे अर्थे सम्बन्धे च इति यः विग्रहः सः युक्तः एव। पूर्वमुक्तं खलु भो आकृतिः अनित्या इति, ननु च उक्तम् आकृतिः अनित्या इति चेत् न एतदस्ति। नित्या आकृतिः, आकृतिः अनित्या न, अपि तु आकृतिः नित्या इति वदन्ति। कथम् इति चेत् न क्वचिदुपरता इति कृत्वा सर्वत्र उपरता भवति। उपरता इत्युक्ते नष्टा इत्यर्थः, अनभिव्यक्ता इति वा। अभिव्यक्तिः एकत्र न जायमाना इति कृत्वा अन्यत्रापि तस्याः अभिव्यक्तिर्न जायमाना इत्यर्थः न। एकं पुस्तकं नष्टं स्यात्, एकः घटः नष्टः स्यात्, घटान्तरे तु तत् प्राप्यते एव इति कृत्वा आकृतिरपि नित्या इत्यर्थः। प्रतिपकारः अत्र वदति न क्वचिदुपरता इति अनभिव्यक्ता इत्यर्थः।
लोके अद्वैतेन लोके व्यवहाराभावात् व्यवहारे च आकृतेः एकाकार परामर्शहेतुत्वा नित्यत्वम्। इदानीं ब्रह्मज्ञाने सति गोत्वादिरूपा या जातिः वर्तते सा अनित्या इति सम्यक्, परन्तु लोके अस्माभिः इदानीं तथा अद्वैतेन व्यवहारः क्रियते वा? गौः इति पश्यामि चेत् अहमेव तदिति तु वयं व्यवहारं न कुर्मः, सम्यक् खलु? भिन्नः भेदेन द्वैतेन व्यवहारः वर्तते लोकेन तु अद्वैतेन। तर्हि लोके इदानीं द्वैतेन व्यवहारः वर्तते इति कृत्वा तादृशे व्यवहारे गोत्वादिरूपा या जातिरस्ति सा तु इदानीं सर्वासु अपि गोषु एकाकारतया एव प्रतीयते इति कृत्वा जातेः नित्यत्वमेव इति प्रतिपादयन्ति। अवगतं वा एतावत्? आं महोदय। कथं खलु? सर्वेषां कृतेपि स्पष्टम् इति चिन्तयामि। तर्हि सिद्धे शब्दे अर्थे सम्बन्धे च इति यः विग्रहः सः द्रव्यपक्षेऽपि युक्तः आकृतिपक्षेऽपि युक्तः इति जातम्। तावत् स्पष्टं खलु? अद्य एतावदेव भवतु। एतावद् सम्यक् एकवारम् अवलोकयामः। यदि अत्र संशयादिकं सर्वम् अस्ति चेत्, यदि इदानीं प्रष्टुं शक्यते, नास्ति चेत् एकवारम् इतोपि पठित्वा श्वः अपि प्रष्टुं शक्नुवन्ति। एतावद् भवतु अद्य। यदि प्रश्नाः सन्ति चेत् प्रष्टुं शक्यते, नास्ति चेत् समापयामि। निमेषु चतुष्टयं वर्तते। प्रश्नस्य अवसरः अस्ति चेत् प्रष्टुम् अर्हामः। महोदये, प्रदीपटीकायाः किमपि आङ्ग्लभाषायां पुस्तकं वर्तते वा? श्रूयते किल महोदये? श्रूयते श्रूयते। माध्यमेन तु उपलब्धं पुस्तकं, परन्तु आङ्ग्लभाषायां तु अपि वर्तते चेत् एकवारं दृष्ट्वा वदामि अहमस्तु। अहं न आङ्ग्लभाषया अस्ति वा न वा इति अहं न जानामि स्पष्टं, ज्ञात्वा वदिष्यामि। अस्तु महोदय, धन्यवादः। तर्हि वयम् अधुना अत्र समापयामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाया परं कर्म विद्यान्याशिल्पनैपुणम्। सर्वेभ्यः धन्यवादाः।